नमः सर्वसंपत्तिपूरण्यै नमः सर्वमन्त्रमयै नमः सर्वद्वन्द्वक्षयङ्कर्यै नमः सर्वसौभाग्यदायकचक्रस्वामिन्यै नमः सम्प्रदायोगिन्यै नमः सर्वसिद्धिप्रदे नमः सर्वसम्पत्प्रदे नमः सर्वप्रियङ्कर्यै नमः सर्वमङ्गलकारिण्यै नमः सर्वकामप्रदे नमः सर्वदुःखप्रशमन्यै नमः सर्वदुःखविमोचन्यै नमः सर्वमृत्युप्रशमन्यै नमः सर्वविघ्ननिवारिण्यै नमः सर्वाङ्गसुन्दर्यै नमः सर्वसौभाग्यदायिन्यै नमः सर्वार्थसाधकचक्रस्वामिन्यै नमः कुलोत्तीर्णयोगिन्यै नमः सर्वज्ञै नमः सर्वशक्त्यै नमः सर्वैश्वर्यप्रदायिन्यै नमः सर्वज्ञानमयै नमः सर्वव्याधिविनाशस्वरूपायै नमः सर्वपापहरे नमः सर्वानन्दमयै नमः सर्वरक्षास्वरूपिण्यै नमः सर्वेष्टफलप्रदे नमः सर्वरक्षाकरचक्रस्वामिन्यै नमः निगर्भयोगिन्यै नमः वसिन्यै नमः कामेश्वर्यै नमः मोदिन्यै नमः विमलायै नमः अरुण्यै नमः जैन्यै नमः सर्वेश्वर्यै नमः कौलिन्यै नमः सर्वरोगहरचक्रस्वामिन्यै नमः रहस्ययोगिन्यै नमः वाणिन्यै नमः चापिन्यै नमः वासिन्यै नमः अंकुशिन्यै नमः महाकामेश्वर्यै नमः महावज्रेश्वर्यै नमः प्रदचक्रस्वामिन्यै नमः अतिरहस्ययोगिन्यै नमः श्रीमहाभट्टारिकायै नमः सर्वानन्दमयचक्रस्वामिन्यै नमः परापररहस्ययोगिन्यै नमः विपुरे नमः विपुरेशै नमः विपुरसुन्दर्यै नमः विपुरवासिन्यै नमः विपुराश्रियै नमः विपुरमालिन्यै नमः विपुरासिद्धै नमः विपुराम्बायै नमः महात्रिपुरसुन्दर्यै नमः महामहेश्वर्यै नमः महामहाराज्ञै नमः महामहाशक्त्यै नमः महामहागुप्ते नमः महामहाज्ञप्ते नमः महामहानन्दे नमः महामहास्कन्दे नमः महामहाशयै नमः महामहाश्रीचक्रनवरसाम्राज्ञी नमस्ते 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 वासिपदर्शनम् कन्यकायै नमः अमृतायै नमः अमलायै नमः अष्टैश्वर्यप्रदायिन्ये नमः असुरान्तकायै नमः आदिशक्त्यै नमः आत्मस्वरूपिण्यै नमः आदिमध्यान्तरहितायै नमः ओंकारमातृकायै नमः करुणामय्यै नमः कात्यायन्यै नमः कुसुमगुप्ततनयावतारायै नमः कोटिसूर्यनमप्रभायै नमः मंगलमाणिक्यशोभितायै नमः ज्ञानगम्यायै नमः चन्द्रवदनायै नमः चतुष्षष्टिकलारूपिण्यै नमः चतुर्विंशतितत्त्वज्ञायै नमः चित्शक्त्यै नमः जगन्मात्रे नमः जगदाधारायै नमः जयायै नमः जरामरणनाशिन्यै नमः जितेन्द्रियायै नमः
व्यापकायै नमः निरञ्जनायै नमः निराकारायै नमः निर्गुणायै नमः प्रकृत्यै नमः पराशक्त्यै नमः प्रसन्नायै नमः पञ्चभूतात्मिकायै नमः परायै नमः ॐ ब्रह्मायै नमः स्थापनासिन्यै नमः पद्ममालादायै नमः पवनासिन्यै नमः वैरासिन्यै नमः भक्ताभीष्टप्रदायिन्यै नमः भक्तजनध्येयायै नमः ब्रह्मविद्याप्रदायिन्यै नमः स्वरूपायै नमः ब्रह्मानन्दायै नमः ब्रह्माण्डश्रेणिमणिमेखलायै नमः भास्कर्यै नमः बोधसुन्दर्यै नमः महामन्त्रायै नमः मायामोहनासिन्यै नमः महनीयगुणात्मिकायै नमः महाकायै नमः महालक्ष्म्यै नमः वेदगम्भीरनिष्फलायै नमः यज्ञस्वरूपिण्यै नमः रत्नसिंहासनासीनायै नमः वसुप्रदायै नमः वन्दश्रीपदाम्बुजायै नमः वाजनीलज्जगायै नमः वाञ्छाकत्रायै नमः वैश्वानेत्रदीपायै नमः वैश्वदेव्यै नमः ओमाकारायै नमः सुवन्धायै नमः विश्वजनन्यै नमः वेदान्तवेद्यायै नमः असगैर्यै नमः शरणागतवत्सलायै नमः श्रद्धायै नमः शान्तायै नमः शाम्भट्यै नमः शारदायै नमः द्विचक्रसञ्चारिण्यै नमः हृदायै नमः सर्वाशास्तमातृकायै नमः सावित्र्यै नमः सुधायै नमः सुप्रसन्नायै नमः भुजमण्डलसंस्थायै नमः सितायै नमः क्षेमकारिण्यै नमः श्रीवासनीयस्तोत्रनामानि पूजां समर्पयामि గౌరీ అష్టోత్తరం చెప్తారు ఆకు తెచ్చుకుంటాడు ఆకు లేదంటే ముద్ద లేదు ఓం గౌరీ నమః సుమేషధన్యే నమః గిరిరాజతరుభవాయ నమః సుధాంబికాయ నమః జగన్మాత్రే నమః సంకల్పకుటుంబిన్యే నమః వీరభద్రప్రసదే నమః విశ్వగాపిన్యే నమః విశ్వరూపిణ్యై నమః అష్టమూర్త్యాత్మికాయ నమః అష్టదారిద్ర్యశమన్యై నమః శివాయ నమః శాంభవ్యై నమః శాంకర్యై నమః బాలాయ నమః
మరి ఇంకొకటి ఆగస్టు 9వ తేదీ వైశ్య విద్యార్థి వసతి గృహం వారు నోట్ బుక్స్ ఉచితంగా పంచుతారు. మీకు ఎవరికైనా కావాల్సి ఉంటే ఒక్కొక్కరికి 5 నోట్ బుక్స్ ఉచితంగా ఇస్తారు.